गणेशपुराणं क्रीडाखण्ड सप्तपञ्चाशत्तमोऽध्यायः। काशीराजस्य बन्धनम्। कावाच तस्मिन् प्रयाते दैत्येन्द्रे प्राग्गुल्मेषु गता नराः धावमानान् नृपं प्रोच्युर्भुक्तवन्तं नरान्तकः। आगतो दैत्यराजोऽसौ चतुरङ्गबलान्वितः पौरावादित्रनिर्घोषान् श्रुत्वा चक्रुर्महास्वनान्। कोलाहलो महानासीत् लोकानां नगरे भृशम् पलायिता दश दिशो लोकप्राणपरीप्सया। राजात भोजनं त्यक्त्वा प्रोत्तस्थो स्पर्शवानिव कृत्वा युद्धक्षमं वेषं लोकानाज्ञापयत्पुरा। सज्जे भवन्तु युद्धाय भेरीशब्दम् अकारयत्। खड्गचर्मधरो राजा नृशङ्गे चापवाण्बली। तनुत्राणि च कंकाली पुपूजेतं विनायकम्। जयपूर्वे च तं स्मृत्वा नत्वा चाश्वं समारुहत्। तृतीयमाणकारावं श्रुत्वा सेनाचराययोः सन्नद्धास्त्वरमाणाश्च पत्यश्वस्यन्दनैर्गजैः। अतिप्रहृष्टास्ते योधास्त्रैलोक्यग्राससाहसाः। नगर्य पूर्वभागे स वेदिकायां स्थितो नृपः। अमात्यान् सर्ववीरांश्च ददौ वस्त्रधनानि सह। उवाच समयोऽयम्बो दर्शयन्तु पराक्रमम्। विनायकानुग्रहाणो न भयं वेद्यते क्वचित्। तथापि बलवान् दैत्यो बलाज्जिज्ञेव सुन्दराम्। जयस्य नियमो नास्ति दैवाधीनाश्च पुरुषाः। न सेनालक्षभागेन विद्यते तो ब्रवीम्यहम्। क्व सागर क्व कुम्भोदं क्व कद्योत क्व वारविः। तेनैव रक्षिता साम्ना स्थिता राज्यश्रिया वयम्। अपराधा सुबहवो जाता नो मस्तके ततः। कियन्तो नियत दैत्या विनायकबलेन च। त्यक्त्वा सामा प्रयातोऽसौ विचार क्रियतां हितः। मुनिरुवाच तत्र ब्रवीन् महामात्यो राजानं भयविह्वलम्। चतुर्भिर्बुद्धिमद्भिस्त्वं याहि दैत्यं नरान्तकं। शरणं स्वस्वकार्यार्थे नीचानुशरणं शुभम्। बृहस्पति मतं राजन् ब्रवीमि ते शृणुष्व तत्। श्रुत्वा तत् कुरु राजेन्द्र ततः क्षेमं भविष्यति। बृहस्पतिरुवाच कन्या प्रदान सह भोजन वस्त्रदान। सामाविधान नमन प्रणयमाणैः। तत्कीर्तिकीर्तन तदाप्त जनानुवाद।
वाक्यैरुपायनिचयैरहितान्विहं स्यात्। मुनिर्वाच स चेद्विनायकं याचेत् दत्त्वा राज्यस्य रक्षणम् कर्तव्यमिति मे भाति स्वहितं तद्विचिन्त्यताम्। ततः सर्वजनसाधु सद्विति प्राब्रुवन् नृपम् सम्यक् उक्तं अमात्येन वैरच्छेदाय भो नृप। विचारयत्सु तेष्येवं दैत्यास्ते बलवत्तराः रुरुधुस्तां पुरीं सैन्यैः सर्वे ते शलभा इव। मध्ये गतान् नरान् दृष्ट्वा ददाहुस्तां पुरीं कलाः प्रज्ज्वलमहानग्नेश्चतुर्दिक्षु विदिक्षु च। धूमेनाच्छादितपनो न प्राज्ञायत किञ्चन कल्पान्त इव तत्रासि लोकानामतिदारुणः। ध्रियन्ते ते परैर्येऽग्ने भयाद्यान्ति बहिर्नराः सबालायोषितश्चापि लिलिङ्गुश्च चोचम्बिरे। पतिव्रतास्यजुप्राणान् लज्जयाति परिप्लुताः आरुह्य गोपुरं काश्चित् देहत्यागं प्रचक्रिरे। अपरास्तत्यजुप्राणां शस्त्रैपाशैर्वेषैरपि अतिरम्य धृतदूतैर्नीतास्ता स्वामिनं प्रति। नरान्तकेन भुक्त्वा ताः प्रेषिता नगरं स्वयम्। एवं तं प्रलयं दृष्ट्वा मात्यानुचे नृपः पुनः अस्मत्समक्षं योषाश्चेन्नीता दुरात्मभिः। तदा यशो महन्न स्यात् तस्मात् युध्यामहे सुरैः। एवमुक्त्वा स्वमश्वं स प्रेरयन् युद्धदुर्मदः सज्जं कृत्वा धनुः सद्यो बाणवृष्टिमथकरोत्। आच्छादितो रश्म्यमाली दैत्यमोहमुपागमन् धारा धरा यथा धारा विमुञ्चन्ति तथा धनुः। मुञ्चति स्म शरैस्ते ते निहता दैत्यसञ्चयाः। केचिन्मृताश्च भग्नाश्च केचिन्निश्चरणाकृताः। केषां चेदुदरं भग्नं परेषां बाहवो हताः। केषाञ्चित् स्फोटिता नेत्राः केषाञ्चित् उरवोऽपि च। अमात्या सेनया सार्धं काशीराजं समन्वयुः खड्गैः परश्वधैस्ते तान् परवीरान् निजघ्निरे। तदाघातैर्हता केचित् पतिता भूतले परे तेऽपि दैत्यमहाशस्त्रैर्निजघ्नुस्तान् रणाजिरे। अन्धकारे महारौद्रे सेनाधूलीकृते परे निजघ्नुरेव शस्त्रैस्ते वीरान् स्वांश्च पराणपि। मल्लयुद्धं च चक्रुस्ते परस्परजिगीषय अश्वारूढैर्गजारूढैः रथारूढैः पदातिभिः। पदाताश्च रथारूढा युयुधु शस्त्रसायकैः। एवं सम्भ्रान्तमभवत् तद्युद्धं तुमुलं परैः।
प्रभग्ना दैत्यसेना सा तदा याता पराङ्गमुखी सिंहनादं चकारोच्चैः काशीराजो जयान्वितः हर्षात् सेनान्तरं यात निघ्नन् युद्धे वरान् भिन्दन् सेना महाघोरां युद्धावेशी गजो यथा शतं सहस्रं वीराणां सेनामध्ये जघानसः निघ्नन्तं तं तथा दृष्ट्वा रुरुधु परसैनिकाः राजायमिति बुद्ध्वा ते सर्व एव समाययुः तच्चराणां महावृष्टिं सोढ्वा दध्रुर्बलादमुम् अमात्ययोस्तु पुत्राभ्यां सह ते दैत्ये पुङ्गवाः सेनाचरा महाशब्दं धृतो राजेति चक्रिरे तत सेनाचरा राज्ञो धृता केचित् पलायिताः मृता केचित् क्षता केचित् चरणं केऽपि तान्ययुः महावने महोक्षेव बलवद्भिर्वृक्कैरिव अमात्यपुत्रसहितं निन्युर्दूतानरान्तकम् दग्धा च नगरी सर्वा निवार्यै सैनिकैस्तु स ततो नरान्तकस्वीयं जगादवीरसत्तमान् पदर्थयमागतवीरास्तत्कार्यं सिद्धमेव नः न मेऽस्ति गणनाथस्य मुनिपुत्रस्य साम्प्रतम् जिते प्रभो जिता सेना जिते दुर्गे जितं पुरं काशीराजे जिते बालो जित एव न संशयः अथानेष्यति राजायं बालं निग्रहतोऽधुना एवमुक्त्वा ययोवाद्यन् निर्घोषैः स तथा पुरीं काशीराजं पुरस्कृत्य स्तूयमाणोत्त बन्दिभिः यच्चन् वस्तूनि बन्दिभ्यो ददो विप्रेभ्य एव च यच्चन् वस्तूनि बन्दिभ्यो ददो विप्रेभ्य एव च इति श्रीगणेशपुराणे क्रीडाखण्डे राजनिग्रह नाम 57तमोऽध्यायः।